नमः। ऐं बीजम् क्लीं शक्तिः सौं कीलकम् श्रीदेवी खड्गमाला संकीर्तने विनियोगः। ऐं अङ्गुष्ठाभ्याम् नमः क्लीं तर्जनीभ्याम् नमः सौं मध्यमाभ्याम् नमः। ऐं अनामिकाभ्याम् नमः क्लीं कनिष्ठिकाभ्याम् नमः सौं करतलकरपृष्ठाभ्याम् नमः। ऐं हृदयाय नमः क्लीं शिरसे स्वाहा सौं शिखायै वषट्। ऐं कवचाय हुं क्लीं नेत्रत्रयाय वौषट् सौं अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् तादृशम् खड्गम्